ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वर वरद सर्वजनं मे वशमो नय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यै करूपिण्यै ओम नमः शिवाय। ओम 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 श्री गुरुभ्यो नमः। मोगिलचल वेणुगोपाल दत्तात्रेय स्वामिने ओम श्रामं जामयि ओम श्रां दों त्रं गणं ओम नमः शिवाय। वेणु दत्तात्रेय ओम ऐं द्रौ ब्रूं श्रीं वेणु दत्तलक्ष्मी देव्यै नमः। ओम ह्रीं राम ह्रीं राम विष्णुशक्तये नमः। कमलाल श्रीमेरु चक्रमा नमः। ओम नमो विनायकाय। ओम विघ्नेश्वराय नमो। गणेशाय नमः। ओम श्री गणेशाष्टकं सर्वे ऊचुः। ततोऽनन्त शक्तेरनन्ताश्च जीवा यतो निर्गुणाद प्रमेय गुणास्ते यतो भाति सर्वं त्रिधा भेद भिन्नो सदा तं गणेशं नमामो भजामः। यतोऽनन्त शक्तेरनन्ताश्च जीवा यतो निर्गुणाद प्रमेय गुणास्ते यतो भाति सर्वं त्रिधा भेद भिन्नो सदा तं गणेशं नमामो भजामः। यतश्चाविरासि जगत्सर्वमेतत् तथाब्दासनो विश्वगोप्ता सथेन्द्रादयो देव संघा मनुष्य सदा तं गणेशं नमामो भजामः। यतो वह्निभानुभवो भूज्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्तावरा जंगमा वृक्षसंघा सदा तं गणेशं नमामो भजामः। यतो दानवा किन्नरा यक्षसंघा यतश्चारणवर्णस्वापदाश्च यतः पक्षिकीटा यतो विरुदश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषदान्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तविघ्नस्तथानेकरूपाः यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्त शक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिनानां सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठमनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। श्रीगणेश उवाच पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यां त्रिदिनं षष्ठस्य का सर्वकार्यं भविष्यति यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्ध्यां तु सोऽष्टसिद्धिरवाप्नुयात् यः पठेन्मासमात्रं तो दशवारं दिने दिने समोचयेद्बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेद् विद्यां पुत्रादि पुत्रमाप्नुयात् वाञ्छिता लभते सर्वानेकविंशतिवारतः यो जपेत् परया भक्त्या
गजानन परो नरः एवमुक्त्वा ततो देवश्चान्तर्धानं गतः प्रभुः इति श्रीगणेशपुराणे उपासनाखण्डे श्रीगणेशाष्टकं सम्पूर्णम्। ॐ श्रीविघ्नेशाय नमः। इच्छासिद्धि गणेशाष्टकं जनार्दवाचको गश्च नाश्च निर्वाणवाचकः शङ्करश्च परं ब्रह्मा गणेशं प्रणमाम्यहम् एकशब्दः प्रधानर्थो दन्तदन्तश्च बलवाचकः बलं प्रधानं संस्मरेदेकदन्तं नमाम्यहम् दीनार्दवाचको हेरम्बा बालवाचकः दीनानां परिपालकं हेरम्बा प्रणमाम्यहम् विपत्तेः वाचको विघ्नो नायकः खण्डवारकः विथखण्डनकारकं नमामि विघ्ननायकम् विष्णुदत्ति च नैवेद्यैर्यस्य लम्बोदरं पुरा चित्रदत्तैश्च विविधैः वन्दे लम्बोदरन्तं सोत्पकारोश्च यत्कर्णो विघ्नवारणकारणो सम्पदो ज्ञानरूपा च सम्पदो सोत्पकर्णानमाम्यहम् विष्णुप्रसाद पुष्पं च यन्मूर्धने मुनिदत्तकम् तद्गजेन्द्रवक्त्रायुक्तं गजवक्त्रं नमाम्यहं गुहस्त्याग्रे च जातो यमाविर्भूतो वन्दे गुह्याग्रजं सर्वदे विभूतो हरालये वन्दे गुह्याग्रजं सर्वपूजितं हरालये। शुभं भूयात्। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। ओम शांति शांति शांति। स्वस्ति।